का नंद संदोह रूपम स्फुर्जद्रासादिलीलामृत जलधि भरा क्रांत सर्वोपि शश्वत तस्यैवात्मानुभाव प्रकटन हृदय स्याज्ञया प्रादुरासीत् भूमो यः सन्मनुष्याकृतिरतिकरुणस्तं प्रपद्ये हुताशम् नाविर्भूयाद्भवांश्चेदधिधरणितलं भूतनाथोदिता सन् मार्गध्वान्तान्धतुल्या निगमपथगतौ देवसर्गेऽपि जाताः गोषाधीशं तदेमे कथमपि मनुजाः प्राप्नुयुर्नैव दैवी सृष्टिर्व्यर्था च भूयान्निजफलरहिता देव वैश्वानरैषा नयन्यो वाग्धीशा श्रुतिगणवचसां भावमाज्ञातुमिष्टे यस्मात् साध्वी स्वभावं प्रकटयति वधुरक्रतः पत्युरेव तस्मात् श्रीवल्लभाख्यत्वदुदितवचनादन्यथा रूपयन्ति ्रान्तायेते निसर्गत्रिदशरिपुतया केवलान्दन्तमोगाः प्रादुर्भूतेन भूमो व्रजपतिचरणं भोजसेवाख्यवर्त्म प्राकट्यं यत्कृतं ते तदुत निजकृते श्रीहुताशेति मन्ये यस्मादस्मिन् स्थितो यः किमपि कथमपि क्वाप्युपाहर्तुमिच्छ यद्धा तद्गोपिकेशः स्ववदनकमले चारुहासे करोति उष्णत्वैकस्वभावोऽप्यतिशिशिरवचः पुञ्जपीयूषवृष्टि कार्तेष्वत्युग्रमोहासुरनुषु युगपत्तापमप्यत्र कुर्वन् स्वस्मिन् कृष्णास्य तां त्वं प्रकटयसि च नो भूतदेवत्वमेतत् यस्मादानन्ददं श्रीव्रजजननिचये नाशकं चासुराग्नेः आम्नायोक्तं यदम्भो भवनमनलतस्तच्च सत्यं विभूयत् सर्गादौ भूतरूपारभवदनलतः पुष्करं भूतरूपम् आनन्दैकस्वरूपात्वदधिभूयद्भुत्कृष्णसेवारसाब्धिः चानन्दैकस्वरूपस्तदखिलमुचितं हेतुसाम्यं हि कार्ये स्वामिन् श्रीवल्लभाग्ने क्षणमपि भवतः सन्निधाने कृपातः प्राणप्रेष्ठव्रजाधीश्वरवदनदिद्युक्षार्तितापोजनेषु यत्प्रादुर्भावमाप्नोत्युचिततरमिदं यत्तु पश्चादपित्थम् दृष्टेऽप्यस्मिन्मुखेन्दौ प्रचुरतरमुदित्येव तच्चित्रमेतत् अज्ञानाध्यन्धकारप्रशमनपटुताख्यापनाय त्रिलोक्याम् अग्नित्वं वणितं ते कविभिरपि सदा वस्तुतः कृष्ण एव
प्रादुर्भूतो भवा नित्यनुभव निगमाद्युक्तमानैरवेत्य त्वां श्री श्रीवल्लभे मे निखिल बुधजना गोकुलेशं भजन्ते गोकुलेशं भजन्ते गोकुलेशं भजन्ते। इति श्री विठ्ठलेश्वर विरचितं श्रीवल्लभाष्टकं संपूर्णम्।